अश्वत्थामा बलिर्व्यासो हनूमांश्च विभीषणः कृपः परशुरामश्च सप्तैते चिरजीविनः सप्तैतान् संस्मरेन्नित्यं मार्कण्डेयमथाष्टमं जीवेत् वर्षशतं सोऽपि सर्वव्याधिविवर्जितः पुण्यश्लोको नलो राजा पुण्यश्लोको युधिष्ठिरः पुण्यश्लोका च वैदेही पुण्यश्लोको जनार्दनः हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पञ्चकं हं स्मरेन्नित्यं घोरसङ्कटनाशनम् उमा उषा च वैदेही रमा गङ्गेति पञ्चकम् प्रातरेव स्मरेन्नित्यं सौभाग्यं वर्धते सदा अहल्या द्रौपदी तारा कुन्ती मन्दोदरी तथा पञ्चकन्याः स्मरेन्नित्यं महापातकनाशनम् कश्यपोत्रिर्भरद्वाजो विश्वामित्रोऽथ गौतमः जमदग्निर्वसिष्ठश्च सप्तैते ऋषयः स्मृताः तेषां वंशानुवंशानां वेदमन्त्रस्य द्रष्टॄणां संस्मरामि सदा भक्त्या धर्ममार्गप्रदर्शकान् अयोध्या मथुरा माया काशी काञ्ची ह्यवन्तिका पुरी द्वारावती चैव सप्तैता मोक्षदायिकाः कर्कोटकस्य नागस्य दमयन्त्या नलस्य च ऋतुपर्णस्य राजर्षेः कीर्तनं कलिनाशनम् अनिरुद्धं गजं ग्राहं वासुदेवं महाद्युतिं सङ्कर्षणं महात्मानं प्रद्युम्नं च तथैव च मत्स्यं कूर्मं च वाराहं वामनं तार्क्ष्यमेव च नारसिंहं च नागेन्द्रं सृष्टिसंहारकारकं विश्वरूपं ऋषिकेशं गोविन्दं मधुसूदनं त्रिदशैर्वन्दितं देवं दृढभक्तिमनुपमम् एतानि प्रातरुत्थाय संस्मरिष्यन्ति ये नराः सर्वपापैः प्रमुच्यन्ते स्वर्गलोकमवाप्नुयुः प्रातःकाले पिता माता ज्येष्ठभ्राता तथैव च आचार्याः स्थविराश्चैव वन्दनीया दिने दिने कपिलां दर्पणं धेनुं भाग्यवन्तं च भूपतिम् आचार्यम् अन्नदातारं प्रातः पश्येद्बुधो जनः श्रोत्रियं सुभगां गां च अग्निमग्निचितिं तथा प्रातरुत्थाय यः पश्ये दापद्भ्यः स विमुच्यते स्वर्गैकोभिरदो निवासी पुरुषा रब्धातिशुद्धाध्वर स्वाहाकारवषट्क्रियोत्थममृतं स्वादीय आदीयते आम्नाय प्रवणैरलङ्कृतजुषे मुष्मै मनुष्यै शुभैर्दिव्याक्षेत्रसरित्पवित्रवपुषे
देव्यै पृथिव्यै नमः। समुद्रवसने देवी पर्वतस्तनमण्डले विष्णुपत्नि नमस्तुभ्यं